Yuddha Kanda, which we will start today. Hare Krishna, everyone. We are learning Srimad Valmiki Ramayanam. From there, Gayatri Ramayanam, letters from Gayatri, 24 verses are there that we are learning. So today we will commence from the 16th verse, which is from Yuddha Kanda. All of you repeat after me. Hitam Mahartham Mridu Hetu Samhitam Vyatita Kala Ayati Sampratikshanam. I'm sorry, Kshamam it is. Kshamam. Nishamya Tadvakyam Upastita Jwaraha Prasangavan Uttaram Etad Abravit. Let us see the translation. Ravana replied in a rage after listening to the mellifluous words, those who are most appropriate, well suitable, capable to provide propitious rewards, and full of logic, applicable for the past, present, and future. This is literal translation because unless we see the reference, we will not understand fully the meaning. This shloka is in Trishtup Chandas. Okay, the tune will be different. Bhagavad Gita ka dusra tune hoga. So let us learn by breaking the shloka into 4 parts. Each part will be told twice. Hitam Mahartam Mridu Hetu Samhitam. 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 Vyatita Kalayati Sampratikshamam. Vyatita Kalayati Sampratikshamam. Nishamya Tadvakyam Upastita Jwaraha. Nishamya Tadvakyam Upastita Jwaraha. Prasangavan Uttaram Etad Abravit. Prasangavan Uttaram Etad Abravit. दो पार्ट साथ करके हम सीखेंगे. हितम महार्तम मृदु हेतु संहितम व्यतीत कालायति संप्रतिक्षमम.
हितं महार्थं मृदु हेतु संहितं व्यतीतकालायति संप्रतिक्षमम् हितं महार्थं मृदु हेतु संहितं व्यतीत कालायति संप्रतिक्षमम् हितं महार्थं मृदु हेतु संहितं व्यतीतकालायति संप्रतिक्षमम् निशम्य तद्वाक्यम् उपस्थितज्वरः प्रसंगवान् उत्तरम् एतत् अब्रवीत् निशम्य तद्वाक्यम् उपस्थितज्वरः प्रसंगवानुत्तरम् एतत् अब्रवीत् निशम्य तद्वाक्यम् उपस्थितज्वरः प्रसंगवान् उत्तरम् एतत् अब्रवीत् निशम्य तद्वाक्यम् उपस्थितज्वरः प्रसंगवानुत्तरम् एतत् अब्रवीत् Now full shloka. हितं महार्थं मृदु हेतु संहितं व्यतीत कालायति संप्रतिक्षमम् निशम्य तद्वाक्यम् उपस्थितज्वरः प्रसंगवान् उत्तरम् एतत् अब्रवीत् हितं महार्थं मृदु हेतु संहितं व्यतीतकालायति संप्रतिक्षमम् निशम्य तद्वाक्यम् उपस्थितज्वरः प्रसंगवानुत्तरम् एतत् अब्रवीत् One more time. हितं महार्थं मृदु हेतु संहितं व्यतीत कालायति संप्रतिक्षमम् निशम्य तद्वाक्यम् उपस्थितज्वरः प्रसंगवान् उत्तरम् एतत् अब्रवीत् हितं महार्थं मृदु हेतु संहितं व्यतीतकालायति संप्रतिक्षमम् निशम्य तद्वाक्यम् उपस्थितज्वरः प्रसंगवानुत्तरम् एतत् अब्रवीत् अब ये ट्यून में सीखेंगे त्रिष्टुप छंदस हितं महार्थं मृदु हेतु संहितं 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 व्यतीत कालायति संप्रतिक्षमम् व्यतीतकालायति संप्रतिक्षमम् व्यतीत कालायति संप्रतिक्षमम् व्यतीतकालायति संप्रतिक्षमम् निशम्य तद्वाक्यम् उपस्थितज्वरः निशम्य तद्वाक्यम् उपस्थितज्वरः निशम्य वाक्यम् तद्वाक्यम् उपस्थितज्वरः निशम्य तद्वाक्यम् उपस्थितज्वरः प्रसंगवान् उत्तरम् एतदब्रवीत् प्रसंगवान् उत्तरम् एतदब्रवीत् अभी दो पार्ट एक साथ हितं महार्थं मृदु हेतु संहितं व्यतीत कालायति संप्रतिक्षमम् हितं महार्थं मृदु हेतु संहितं व्यतीत कालायति संप्रतिक्षमम् I should recite entire shloka now, no? Yes, Prabhu. Wait one more time. I will take full shloka. हितं महार्थं मृदु हेतु संहितं
व्यतीतकालायति सम्प्रतिक्षमम् निशम्य तद्वाक्यमुपस्थितज्वरः प्रसङ्गवान् उत्तरम् एतदब्रवीत् इदं महार्थं मृदुहेतुसंहितं व्यतीतकालायति सम्प्रतिक्षमम् निशम्य तद्वाक्यमुपस्थितज्वरः प्रसन्नवान् हितं महार्तं मृदुहेतुसंहितं व्यतीतकालायति सम्प्रतिक्षमम् निशम्य तद्वाक्यम् उपस्थितज्वरः प्रसङ्गवान् उत्तरम् एतदब्रवीत् इदं महार्थं मृदुहेतुसंहितं व्यतीतकालायति सम्प्रतिक्षमम् निशम्य तद्वाक्यमुपस्थितज्वरः प्रसङ्गवान् एतदब्रवीत्. नेक्स्ट श्लोक धर्मात्मा रक्षसां एक मिनट इट इज नॉट रक्षसां एक्चुअली धर्माता के बाद रक्षस श्रेष्ठः संप्राप्तोऽयम् or it is संप्राप्तः अयम् विभीषणः लंका ऐश्वर्यम् इदं श्रीमान् ध्रुवं प्राप्नोति अकंटकम्. Translation: the greatest amongst the demons, Vibhishana, who is the personification of righteousness, has joined with me at its own free will, and it's definite that he will attain the wealth of Lanka. Now let us divide the shloka into 4 forms and learn it. Dharmatma rakshasa shreshtaha sampraptoyam vibhishanaha lankaishwaryam idam shriman ध्रुवं प्राप्नोत्यकंटकम्. दो पार्ट एक साथ. धर्मात्मा रक्षस श्रेष्ठः संप्राप्तोऽयं विभीषणः. धर्मात्मा राक्षस श्रेष्ठः संप्राप्तोऽयं विभीषणः. लंकैश्वर्यम् इदं श्रीमान् ध्रुवं प्राप्नोत्यकंटकम्. लंकैश्वर्यम् इदं श्रीमान् प्राप्नोत्यकंटकम्. पूरा श्लोक. धर्मात्मा रक्षस श्रेष्ठः संप्राप्तोऽयं विभीषणः. लंकैश्वर्यम् इदं श्रीमान् ध्रुवं प्राप्नोत्यकंटकम्. धर्मात्मा राक्षसः लंकैश्वर्यम् इदं श्रीमान् ध्रुवं प्राप्नोत्यकंटकम्.
ध्रुवं शृणुमः यं प्राप्नोति Hare Krishna. Now we will learn in the tune, normal tune. Dharmatma rakshasa sreshtaha श्रेष्ठ Dharmatma rakshasa sreshtaha Sampraptoyam vibhishanaha Sampraptoyam vibhishanaha Lankaishwaryamidam Shriman Dhruvam prapnotyakantakam Dhruvam prapnotyakantakam दो पार्ट एक साथ धर्मात्मा रक्षस श्रेष्ठः संप्राप्तोऽयं विभीषणः धर्मात्मा रक्षस श्रेष्ठः संप्राप्तोऽयं विभीषणः लंकैश्वर्यम् इदं श्रीमान् ध्रुवं प्राप्नोत्यकण्टकम् लंकैश्वर्यमिदं श्रीमान् ध्रुवं प्राप्नोत्यकण्टकम् पूरा श्लोक धर्मात्मा रक्षस श्रेष्ठः संप्राप्तोऽयं विभीषणः लंकैश्वर्यम् इदं श्रीमान् ध्रुवं प्राप्नोत्यकण्टकम् धर्मात्मा रक्षस श्रेष्ठः संप्राप्तोऽयं विभीषणः लङ्कैश्वर्यं श्रीमान् ध्रुवं प्राप्नोत्यकण्टकम् One more time. धर्मात्मा रक्षस श्रेष्ठः संप्राप्तोऽयं विभीषणः लंकैश्वर्यमिदं श्रीमान् ध्रुवं प्राप्नोत्यकण्टकम् संप्राप्तोऽयं विभीषणः लङ्कैश्वर्यमिदं श्रीमान् ध्रुवं प्राप्नोत्यकण्टकम्. Verse number 18. This shloka is also set through Trishtup Chandas. So accordingly we will learn. Yaha Vajrapata Ashani Sannipatan Na Chukshubhe Na api Chachala Raja Sa Ramabana Saha Ramabana Abhihataha Vrisha
आर्तः चचाल चापं च मुमोच वीरः. Let us see the translation. The king, who was least concerned of the hit of Vajrayudha, was troubled by the hit arrow of Rama. He was overwhelmed and sunk into deep grief, become very panicky, and as trembled with fear. Eventually, his active slipped out of his hand. So let us learn this in the Trishta Chandas tune. Yo Vajrapata Shani Sannipataha Patan लिखा है. Normally we continue, therefore Patan is okay. I will repeat. Yo Vajrapata Shani Sannipatan Chukshubhe Napi Chachala Raja. Yes, na prefix is there. Na chukshubhe napi chachala raja. Sa rama bana bihato brushartaha. Sa rama bana bihato brushartaha. Chachala chapam cha mumocha viraha. Chachala chapam cha mamocha viraha. I think we have not gone in the prose mode, right? Yes, Prabhuji. Yo vajra patashani sannipatan. Yo Vajrapata Shani Sannipatan. Yo vajra patashani sannipatan. Yo Vajrapata Shani Sannipatan. Na chukshubhe napi chachala raja. Na chukshubhe napi chachala. Na chukshubhe napi chachala raja. Na chukshubhe napi chachala raja. Ta ramabana bihato brushartaha. Ta ramabana bihato brushartaha. Chachala chapam cha mumocha viraha. Chachala chapam cha mumocha viraha. अभी दो पार्ट. यो वज्रपाता शनि सन्निपातान न चक्षुभे नापि चचाल राजा. यो वज्रपाता शनि सन्निपातान न चक्षुभे नापि चचाल राजा.
यो वज्रपाताशनि सन्निपातान् न यो चुक्षुभे नापि चचाल राजा। यो वज्रपाताशनि वज्रपाताशनिसन्निपातान् न न चक्षुषे चक्षुभे नापि नापि चचाल राजा। राजा। स रामबाणाभिहतो वृषार्तः चचाल चापं च मुमोच वीरः। स रामबाणाभिहतो नाभिहतो वृषार्तः चचाल चापं चापं मुमोच वीरः। मुमोच वीरः। स रामबाणाभिहतो वृषार्तः चचाल चापं च मुमोच वीरः। स रामबाणाभिहतो वृषार्तः चचाल चापं च मुमोच वीरः। यो वज्रपाताशनि सन्निपातान् न चुक्षुभे नापि चचाल राजा। स रामबाणाभिहतो वृषार्तः चचाल चापं च मुमोच वीरः। यो वज्रपाताशनिसन्निपातान् न चक्षुभे नापि चचाल राजा। स रामबाणाभिहतो वृषार्तः चचाल चचाल चापं च मुमोच वीरः। मुमोच वीरः। One more time. यो वज्रपाताशनि सन्निपातान् न चक्षुक्षुभे नापि चचाल राजा। स रामबाणाभिहतो वृषार्तः चचाल चापं च मुमोच वीरः। यो वज्रपाताशनिसन्निपातान् न चक्षुभे नापि चचाल राजा। रामबाणाभिहतो वृषार्तः चचाल चापं च मुमोच वीरः। इसका ट्यून में कल हम सीखेंगे. So now we will say Hare Krishna in this tune. Repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Rama Rama Rama, Hare